नमस्ते प्रिय प्रेक्षकाः। अत्र सारावल्याः स्वीकृतः चतुर्ग्रह योगनिरूपणं ग्रन्थकारः कल्याणवर्मा इत्थं निरूपयति। योगेऽस्मिन् त्रीणि शुभग्रहाणि एकः पापग्रहश्च आगच्छन्ति। एषः योगः सुयोगः भवति। समीचीनरीत्या एव अस्य योगस्य निरूपणं कल्याणवर्मणा कृतमस्ति। भवन्तः श्लोकं पठन्तु। शास्त्रकुशलो नरेन्द्र सुमहामन्त्रः अथवा महाबुद्धिः शशिकुजसौम्यजीवैः यगच्छगदैः पुमान् भवति। अतः श्लोकस्य सारांशः अपि अहं विशदीकरोमि, भवन्तः शृण्वन्तु। अत्र शशिकुजसौम्यजीवैः, शशि इत्यस्य चन्द्रः इत्यर्थः, कुजः अङ्गारकः, सौम्यः सोमस्य अपत्यं पुमान् सौम्यः, चन्द्रपुत्रः बुधः, पुनश्च जीवः जीवयति इति जीवः। अतः एव येषां ग्रहाणां योगे जातः पुमान् कीदृशः भवति? एकस्थगदैः जातः, एकर्क्षगदैः। वृक्षः इत्यस्य राशि इत्यर्थः। एकराशिम् आगताः एषः ग्रहाः कीदृशं नरं जनयति? शास्त्रकुशलं नरं जनयति। एषः जनः शास्त्रकुशलः भवति। शास्त्रे कुशलः शास्त्रकुशलः। सः शास्त्रीयविषये समर्थः भवति इत्यर्थः। शास्त्रमतिः भवति सः इत्यर्थः। पुनः सः नरेन्द्रः भवति, नराणाम् इन्द्रः भवति। सः राजाधिराजः भवति। नरेन्द्रः राजा इत्यर्थः। नराणाम् इन्द्रः नरेन्द्रः राजा अथवा राजतुल्यः। अत्र नराणाम् इन्द्रः इत्यस्य प्रजापतिश्च भवति। अस्मिन् समूहे मुख्यसचिवः, मुख्यमन्त्री अथवा इतर मन्त्रिणश्च नरेन्द्रविभागेषु एव आगच्छन्ति। पुनः सः सुमहामन्त्रः भवति। शोभनः असौ महान् च मन्त्रश्च सुमहामन्त्रः। सः महामन्त्रयुक्तः भवति इत्यर्थः। मन्त्रं जानाति मन्त्रेदिति मन्त्री, सः मन्त्री भवति। अस्मिन् समाजे देवालयविषये तन्त्री प्रमुखः एव सुमहामन्त्रविभागे आगच्छति। तन्त्री देवालयविषयेषु तन्त्रेः महत्स्थानमेव विद्यते। पुनः सः जनः महाबुद्धिः भवति। सः महाबुद्धिशाली भवति। अतः अत्र अस्मिन् योगे येषां चतुर्णां ग्रहाणां योगेन सुयोगेन जातः नरः समीचीनरीत्या एव कल्याणवर्मणा अत्र वर्णितः अस्ति। सुयोगः भवति एषः। समीचीनरीत्या एव अस्य फलनिरूपणं योगेऽस्मिन् जातः नरः अनुभोक्तुं शक्यते। धन्यवादः।